कृत श्री शिवतांडव स्तोत्र द्वारा अर्चनम्। ओम जटाटवी गलज्जल प्रवाह भावितस्थले गलेवलं विलम्बितं भुजङ्गतुङ्गमालिकां डमट्टमट्टमट्टमन्निनादवट्टमरवयं चकार चण्डताण्डवं तनोतु नः शिव। जटाकटाह सम्भ्रम भ्रमन्यलिम्प निर्झरे विलोलवीचि वल्लरी विराजमान मूर्धने धगद्धगद्धगज्ज्वल ललाटपट्टभावके किशोर चन्द्रशेखरे रते प्रदक्षिणं मम धराधरेन्द्र नन्दिने विलासबन्धु बन्धुरस्फुरद्दिगन्त सन्तति प्रमोदमान मानसे कृपा कटाक्ष धोरणे निरुत्त दुर्धरापदि क्वचिद्दिगम्बरे मनो विनोद मे तु वस्तुने जटा भुजङ्ग पिंगल स्फुरत्मणा मणिप्रभा कदम्ब कुङ्कुमद्रव प्रलिप्त दिग्वधूमुखे गोचरीय मे दुरे मनो विनोद मद्भुतं विभर्त भूत भर्तरि सहस्रलोचन प्रभृत्य शेखर प्रसून धूलि धोरणे विधूसराङ्गिपीठ भुजङ्गराज मालयानि बद्ध जाट जूटका श्री चिराय जायतां चकोर बन्धु शेखर ललाट चत्वर ज्वल धनञ्जय स्फुलिङ्गवाणि निपीत पञ्चसायकं नमन्यलिम्पनायकं सुधामयुगलेखया विराजमान शेखरं महाकपालि सम्पदे शिरोजटालमस्तुना कराल भालपट्टिका धगत् धगत् धगज्ज्वल धनञ्जयाहुतीकृता प्रचण्ड पञ्चसायके धराधरेन्द्र नन्दने कुजाकृचित्र पत्रक प्रकल्पनैक शिल्पने त्रिलोचने रतिर्मम नवीन मेघमण्डले निरुद्ध दुर्धरस्फुरत् घोरशेतिने तम प्रबन्ध बद्ध कन्धरा निलिम्प निर्धरे धर सुनोदिगच्छ सिन्धुरा कलानिधान बन्धुरा श्रियं जगद्धुरन्धरा प्रफुल्ल नील पङ्कज प्रपञ्च कालिम प्रभावलम्बि कण्ठ कन्दले रुच प्रबद्ध कन्दर स्मरचिदं पुरचिदं भवचिदं मघचिदं गजचिदान्त गच्छिदं समन्त गच्छिदं भजे अकर्व सर्व मङ्गला कला कदम्ब मञ्जरी रस प्रवाह माधुरी विजृम्भणा मधुरस स्मरान्तकं पुरान्तकं भवान्तकं मघान्तकं गजान्तकान्तकान्तकं समन्तकान्तकं भजे जयत्वद प्रविभ्रम भ्रमद्भुजङ्गम अश्वजातुनिर्गमत्यमत्पुरत्कराल बाल हव्यवाद दिमित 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 रणरङ्गतुङ्ग मङ्गला ध्वनिक्रम प्रवर्तित दृशद्विचित्र तल्पयोर्भुजङ्गमौक्तिकस्रुजो घनिष्ठ रत्न लोष्टयो सुहृद्विपक्ष पक्षयो तृणारविन्द चक्षुषो प्रजामहे महेन्द्रयो समप्रवर्तिकः कदा सदाशिवं भजाम्यहं कदा निलिम्ब निर्धरे निकुञ्जकोटरे वसन् विमुक्त दुर्मति सदा शिरस्तमण्डलिं महद्विलोललोललोचनो ललाम बाललग्नक मन्त्रमुच्चरण कदा सुखी भवामि इमामिनुत्तमेव मुक्तमुत्तमोत्तमं तमं पठस्मरन् ब्रुवन्नरो विशुद्धमेति सन्ततं हरे गुरौ तु भक्तिमासु याति नान्यथा गतिं विमोहनं हृदयहीनं शङ्करस्य चिन्तनं विमोहनं हृदयहीनं शङ्करस्य चिन्तनं पूजावसान समये दशभक्तगीतं यः शम्भुपूजन परं पठति प्रदोषे तस्य स्थिरामृत गजेन्द्र तुरङ्गयुक्तां लक्ष्मीं सदैव सुमुखीं प्रददाति शम्भुः। लक्ष्मी सदैव सुमुखी प्रददाति शम्भुः। ॐ जुं सः ॐ भूर्भुवः स्वः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं वागुर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ स्वः भुवः भुवं सः यूं ॐ ॐ जगदम्बिकायै नमः हरसिद्धिदेव्यै नमो नमः। नमः पार्वती हर महाकाल महाराज की जय, नीलकंठेश्वर महादेव की जय। नमामि समेशान निर्वाण रूपं विभुं व्यापकं ब्रह्म वेद स्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशं भजे। निराकार ओंकार मूलं तुरीयं गिरा ज्ञान गोतितमेशं गिरीशं करालं महाकाल कालं कृपालं गुणागार संसार पारं नतोऽहं तुषारादृशं काशघोरं गम्भीरं मनोभूतकोटि प्रभासि शरीरा स्फुरन्मौलिकालोलिनी चारु गङ्गा लसद्बाल बालेन्दो कण्ठे भुजङ्गा चलत् कुण्डलं भ्रूसु नेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालं मृगादेशचरमां बलं मुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि प्रचण्डं प्रकृष्टं प्रगल्भं परेशं अखण्डं अजं भानुकोटिप्रकाशत्रयः शूलनिर्मूलनं शूलपाणिं भजेऽहं भवानीं पतिं भावगम्यां कलातीतकल्याण कल्पान्तकाले सदा सज्जनानन्द। प्रसीद प्रसीद प्रभो मन्मथारी नयावतु मानाथ पादारविन्दं भजन्ति हलोके परे वानराणां न तावत् सुखं शान्ति सन्तापनाशं प्रसीद प्रभो सर्वभूताधिवास न जानामि योगं जपं नैव पूजां न तोऽहं सदा सर्वदा शम्भुतोभ्यां जरा जन्म दुःखोघातातप्यमानं प्रभो पाहि आपन्नमामि शशम्भो प्रभो पाहि आपन्नमामि शशम्भो प्रभो पाहि आपन्नमामि शशम्भो। रुद्राष्टकमिदं प्रोक्तं विप्रेण हरतोषये ये पठन्ति भक्त्यां तेषां शम्भो प्रसीदति। शिव नमः पार्वतीपतये हर हर कृष्णाय वासुदेवाय हराय परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः।